नमस्कार विद्यार्थी मित्रांनो. मी डॉक्टर विजय पाटील अथर्व अकॅडमीमध्ये आपलं हार्दिक स्वागत करतो. माझे BMS चैतन्य आयुर्वेद महाविद्यालय साकेगाव भुसावळ इथून झालेलं आहे. PGDMS रुबी हॉल क्लिनिक पुणे, MA संस्कृत संगमनेर कॉलेज संगमनेर. एक्सपिरियन्स माझा असिस्टंट प्रोफेसर अश्विन आयुर्वेद महाविद्यालय मांची हिल संगमनेर अहिल्यानगर, असिस्टंट प्रोफेसर MEPS आयुर्वेद कॉलेज हॉस्पिटल अँड रिसर्च सेंटर रिसोड वाशिम, आणि आता असिस्टंट प्रोफेसर म्हणून गव्हर्नमेंट आयुर्वेद कॉलेज बारामती पुणे या ठिकाणी आहे. माझ्या संक्षिप्त संस्कृत नावाने फर्स्ट इयर साठी पुस्तक प्रकाशित आहे. मी फाउंडर प्रेसिडेंट आहे राधाई बौद्धिशी संस्था संचलित मायक्रोविजन अकॅडमी चोपडा डिस्ट्रिक्ट जळगाव. 1st to 12th इंग्लिश मीडियम स्कूल आहे. देन अथर्व अकॅडमी BMSच्या विद्यार्थ्यांसाठी असलेली ही एक आणि एकमेव अकॅडमी. याचा अँड्रॉइड ॲप सुद्धा ऑनलाईन गुगल प्ले स्टोअरवर उपलब्ध आहे. ट्रान्सफॉर्म युअर पोटेन्शियल इन टू रियालिटी हे मोटो घेऊन त्या ठिकाणी अथर्व अकॅडमी सुरू झालेली आहे. हा त्याचा लोगो आहे आणि त्याच लोगोने त्या ठिकाणी ते मिळेल तुम्हाला. ट्रान्झिशनल करिक्युलम मध्ये दररोज आपल्याला पठतु संस्कृतम जे आहे हे पहिल्या दिवसाचं गीत जे आहे ते त्या ठिकाणी आहे. आज तिसरा दिवस. आज आपण अत्र तत्र कुत्र सर्वत्र अन्यत्र आणि एकत्र या 6 टर्म्स आपण शिकणार आहोत. तत्र मीन्स देअर, रेफर टू अ डिस्टंट और प्रीवियसली मेन्शन्ड प्लेस. फॉर एग्जाम्पल, सह तत्र गच्छति, ही गोज देअर. फॉर एग्जाम्पल, वृक्षः तत्र अस्ति. Then atra, here, it refers to a nearby place or the current location. Atra upavishatu means sit here. Kalamah atra asti. Then kutra means where. It used to ask about the location. Bhagwan kutra gacchati. Bhavan kutra gacchati. Where are you going? For example, Rukshah kutra asti? Rukshah tatra asti. Then anyatra, elsewhere, in another place. For example, tatrah na asti, anyatra asti. It is not there, it is elsewhere. For example, Pradhan Mantri अन्यत्र अस्ति, वैद्यः अन्यत्र अस्ति, परिचारकः अन्यत्र अस्ति, औषधम् अन्यत्र अस्ति. Then सर्वत्र, everywhere. It refers to all places or everywhere. For example, सर्वत्र भगवन्तः कीर्तिः अस्ति. The glory of the Lord is everywhere. These adverbs are used to describe locations in various contexts, from near to far and specific to general places. Sarvatra. For example, Vayuhu sarvatra asti. Ishwarah sarvatra asti. Jalam sarvatra asti. Then ekatra. The word ekatra means together or in a unified manner. For example, सर्वे एकत्र कार्यं कुर्वन्ति. Everyone works together. For example, कलमः एकत्र, बालकाः एकत्र, बालिकाः एकत्र. आता याचा आपण एक व्हिडिओ बघूयात ज्याच्यामध्ये अजून तुम्हाला जास्त क्लिअर होईल. अस्मिन् पाठे अत्र तत्र कुत्र अन्यत्र सर्वत्र एकत्र इति एतेषां प्रयोगं पश्यामः. प्रथमं
अत्र इति पदस्य परिचयं प्राप्नुमः। कलमः अत्र अस्ति। दण्डः अत्र अस्ति। पुस्तकम् अत्र अस्ति। अत्र किं किम् अस्ति इति वदन्तु। आसन्दः अत्र अस्ति। चरकसंहिता अत्र अस्ति। अष्टाङ्गहृदयम् अत्र अस्ति। द्वारम् अत्र अस्ति। व्यजनम् अत्र अस्ति। उत्तमं, बहु उत्तमम्। अत्र वयं किं पश्यामः? अस्मिन् वयम् अत्र इति पदस्य प्रयोगं पश्यामः। समीपस्थानम् इति बोधयितुम् अत्र इति पदस्य प्रयोगः भवति। अत्र इति अव्ययपदम् अधिकरणस्य अर्थे अस्ति। यथा वयम् अत्र दृष्टवन्तः। इदानीं तत्र इति पदस्य परिचयं प्राप्नुमः। वृक्षः तत्र अस्ति। मार्गः तत्र अस्ति। व्यजनं तत्र अस्ति। वातायनं तत्र अस्ति। तत्र किं किम् अस्ति इति वदन्तु। मन्दिरं तत्र अस्ति। धेनुः तत्र अस्ति। द्वारं तत्र अस्ति। आपणः तत्र अस्ति। यानं तत्र अस्ति। शोभनं, धन्यवादः। अत्र वयं किं पश्यामः? अत्र वयं तत्र इति पदस्य प्रयोगं पश्यामः। दूरस्थानम् इति बोधयितुं तत्र इति पदस्य प्रयोगः भवति। तत्र इति अव्ययपदम् अधिकरणस्य अर्थे अस्ति। यथा वयम् अत्र दृष्टवन्तः। इदानीं कुत्र इति पदस्य परिचयं प्राप्नुमः। व्यजनं कुत्र अस्ति? व्यजनं तत्र अस्ति। वातायनं कुत्र अस्ति? वातायनम् अत्र अस्ति। वृक्षः कुत्र अस्ति? वृक्षः तत्र अस्ति। दण्डदीपः कुत्र अस्ति? दण्डदीपः तत्र अस्ति। अत्र वयं किं पश्यामः? अत्र वयं कुत्र इति पदस्य प्रयोगं पश्यामः। स्थानविषये कस्मिन् अस्ति इति बोधयितुं प्रश्नकरणे कुत्र इति पदस्य प्रयोगः भवति। कुत्र इति अव्ययपदम् अधिकरणस्य अर्थे अस्ति। इदानीम् अन्यत्र इति पदस्य परिचयं प्राप्नुमः। प्रधानमन्त्री अन्यत्र अस्ति। वैद्यः अन्यत्र अस्ति। परिचारकः अन्यत्र अस्ति। औषधम् अन्यत्र अस्ति। गृहमन्त्री कुत्र अस्ति? गृहमन्त्री अन्यत्र अस्ति। भवतः पिता कुत्र अस्ति? मम पिता अन्यत्र अस्ति। सम्यक्, समीचीनम्। अत्र वयं किं पश्यामः? अत्र वयम् अन्यत्र इति पदस्य प्रयोगं पश्यामः। अदृष्टस्थानविषये अन्यस्मिन् स्थाने इति बोधयितुम् अन्यत्र इति पदस्य प्रयोगः भवति।
अन्यत्र इति अव्ययपदम् अपि अधिकरणस्य अर्थे अस्ति। अधुना वयं सर्वत्र इति पदस्य परिचयं प्राप्नुमः। वायुः सर्वत्र अस्ति। ईश्वरः सर्वत्र अस्ति। जलं सर्वत्र अस्ति। सर्वत्र किं किम् अस्ति इति वदन्तु। ज्ञानं सर्वत्र अस्ति। प्रकाशः सर्वत्र अस्ति। आकाशः सर्वत्र अस्ति। शोभनं बहु समीचीनम्। अत्र वयं सर्वत्र इति पदस्य प्रयोगं पश्यामः। सम्पूर्णस्थानविषये सर्वस्मिन् स्थाने इति बोधयितुं सर्वत्र इति पदस्य प्रयोगः भवति। सर्वत्र इति अपि अव्ययपदम् अधिकरणस्य अर्थे अस्ति। अधुना एकत्र इति पदस्य परिचयं प्राप्नुमः। कलमः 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 कलमाः एकत्र। बालकः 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 बालकाः एकत्र। बालिका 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 बालिकाः एकत्र। कलमाः एकत्र सन्ति। बालकाः एकत्र सन्ति। बालिकाः एकत्र सन्ति। भवन्तः वाक्यानि वदन्तु। अङ्गुल्यः एकत्र सन्ति। छात्राः एकत्र सन्ति। व्यजनानि एकत्र सन्ति। उत्तमम्। अत्र वयं किं पश्यामः? अत्र वयं एकत्र इति पदस्य प्रयोगं पश्यामः। एकस्मिन् स्थाने इति बोधयितुं एकत्र इति पदस्य प्रयोगः भवति। एकत्र इति पदम् अधिकरणस्य अर्थे अस्ति। एवम् अत्र वयम् अत्र तत्र कुत्र अन्यत्र सर्वत्र एकत्र इति एतेषां विषये पठितवन्तः। इदानीम् एतेषां पदानां प्रयोगं ज्ञातुम् एकं सम्भाषणं पश्यामः। एषः ग्रन्थालयः अस्ति। अत्र छात्राः विविधान् ग्रन्थान् पठन्ति। एतत् ग्रन्थालयप्रमुखस्य छात्राणां च सम्भाषणम् अस्ति। वयं सावधानं शृणुमः। नमस्ते। नमस्ते। महोदय, अष्टाङ्गहृदयम् अस्ति किम्? अस्ति, तत्र पश्यतु। श्रीमन् माधवनिदानं कुत्र अस्ति? माधवनिदानम् अत्र अस्ति। चरकसंहिता कुत्र अस्ति? चरकसंहिता अन्यत्र अस्ति। आगच्छतु, दर्शयामि। महोदय, राजनिघण्टुः कुत्र अस्ति? राजनिघण्टुः प्रथमकपाटिकायाम् अस्ति। महोदय, सर्वाणि पुस्तकानि एकत्र न भवन्ति किम्? आम्, सर्वाणि पुस्तकानि एकत्र न भवन्ति। महोदय, किं पुस्तकं कुत्र अस्ति इति वयं कथं जानीमः? पश्यन्तु, संहिताः अत्र भवन्ति। कोशग्रन्थाः अत्र न भवन्ति। ते
तत्र भवन्ति। इतरभाषाटीकाः तत्र भवन्ति। प्राचीनाः अपूर्वाः च ग्रन्थाः अत्र तत्र वा न भवन्ति। ते अन्यत्र संरक्षिताः भवन्ति। किं पुस्तकं कुत्र अस्ति इति कुत्रापि लिखितम् अस्ति किम्? आम्, एतत् पत्रकं परिशीलयन्तु। किं पुस्तकं कुत्र अस्ति इति अत्र लिखितम् अस्ति। धन्यवादः। स्वागतम्। एवम् अस्मिन् सम्भाषणे वयम् अत्र तत्र कुत्र अन्यत्र सर्वत्र एकत्र इति एतान् बिन्दून् ज्ञातवन्तः। अग्रिमे पाठे पुनः मेलिष्यामः। धन्यवादः। ओके, तर आपण इथे आज थांबूया. धन्यवाद.